विश्वस्याभिनवोन्मेषान् दिव्यवाचा विवृण्वति सेयं साप्ताहिकी सद्भिः सेव्यतां संवितन्वति। अयि सुहृद्वराः श्रोतारः, आकाशवाण्याः सुविशिष्टस्य संस्कृत साप्ताहिकी कार्यक्रमस्य अभिनवे अंकेऽस्मिन् भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनम् अंकम् आदाय समुपस्थितोऽस्मि अहं दिव्यानन्द झाः। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु, मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अयि सुधी श्रोतारः, जानीमः वयं यत् सज्जनाः कदापि मनसा वाचा कर्मणा वा कस्यचिदपि अहितं न कुर्वन्ति। ते बुद्धिमन्तः सर्वदैव पापात् दूरे तिष्ठन्ति। एतादृक् भावभरितं सुभाषितमेकम् आदाय उपस्थितास्ति मम सहयोगिनी लता। तर्हि श्रूयतां भवद्भिः। पापानुबन्धं यत् कर्म यद्यपि स्यान्महाफलम् तन्न सेवेत मेधावी शुचिः कुशलता यथा। पाप से संबंध रखने वाला जो कर्म है उसका कितना भी बड़ा लौकिक सुख क्यों ना हो, बुद्धिमान पुरुष को उसका सेवन नहीं करना चाहिए। सत्यम् उचितमेवोक्तम् बुद्धिमताम् विषये अस्माभिरपि एवमेवाचरणीयम्। मित्राणि, सम्प्रति अग्रेसरामः प्रसंग प्रभागम् प्रति। जगतः आत्मनः नक्षत्रग्रह ताराणाम् अधिपस्य भुवनेश्वरस्य दिनकरस्य भगवतः सूर्यस्य भावपूर्ण स्तवनम् विदधाति सुमधुरेण स्वरेण अस्माकम् सहयोगी नरेन्द्र सेमवालः। नमः सवेत्रे जगदेकचक्षुषे, नमः सवेत्रे जगदेकचक्षुषे, जगत्प्रसूति स्थितिनाशहे तवे, त्रयीमयाय त्रिगुणात्मधारिणे, त्रयीमयाय त्रिगुणात्मधारिणे, विरंचि नारायण शंकरात्मने, यन्मंडलम् गूढमते प्रबोधम्, धर्मस्य वृद्धिं कुरुते जनानां, यत् सर्वपापक्षयकारणं च, यत् सर्वपापक्षयकारणं च, पुनास्तु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं ज्ञानघनं त्वगम्यम्, यन्मण्डलं ज्ञानघनं त्वगम्यम्, त्रैलोक्यपूज्यं त्रिगुणात्मरूपम्, समस्ततेजोमयदेव्यरूपम्, समस्ततेजोमयदेव्यरूपम्, पुनातु मां तत्सवितुर्वरेण्यम्। अयि जागरूकाः श्रोतारः, इह परिवर्तिनि संसारे प्रतिदिनं नूतनानि विविधानि परिवर्तनानि अक्षिलक्षी भवन्ति। तेषां ज्ञानम् अस्मत्कृते नितराम् आवश्यकम्। अतः एतदेव तथ्यं मनसि निधाय प्रस्तूयते साप्ताहिको वैश्विकः वृत्तान्तः साप्ताहिकी वार्ताभागे। अद्य अशेष जगतः साप्ताहिक्यो वार्ताः आदाय उपस्थितो वर्तते अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। प्रधानमन्त्री नरेन्द्र मोदी अद्य जगतः सर्वोत्तम बृहत्तमस्य सूच्यौषधाभियानस्य दृश्यांकन माध्यमेन शुभारम्भम् अकरोत्। कोविड संक्रमणस्य निराकरणाय अभियानमिदं आभारतं प्रारब्धम्। प्रधानमन्त्री कौशल विकास योजनायाः तृतीयं चरणं गतदिने प्रारब्धम्। कौशल विकासोद्यमिता मन्त्रालयस्य नेतृत्वे देशस्य 600 जनपदेषु योजनेयं प्रारब्धा। संसदः आयव्यय पत्रकसत्रम् अस्य मासस्य 39 दिनांके प्रारप्स्यते। फरवरी मासस्य प्रथमे दिने केन्द्रीयम् आयव्यय पत्रकम् प्रस्तोष्यते।
विश्व स्वास्थ्य संघटनस्य दलमेकं कोविड संक्रमणस्य कारणानि ज्ञातुं चीनस्य वुहान नगरं सम्प्राप्तम्। अवधेयमस्ति यत् कोविड संक्रमणस्य प्रथमं प्रकरणं वुहान नगरे प्राप्तमासीत्। भारत ऑस्ट्रेलिया देशयोर्मध्ये प्रवर्तमानायाः क्रिकेट निकष श्रृंखलायाः अन्तिमा स्पर्धा ब्रिस्बेन नगरे प्रवर्तते। आकाशवाण्या अस्याः स्पर्धायाः साक्षात् श्रव्य प्रसारणं विधीयते। मान्याः श्रोतारः, अद्य ज्ञान विज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते संस्कृत संस्कृति सेवा तत्पराः संस्कृत भारत्याः अखिल भारतीय संघटन मन्त्री दिनेश कामत वर्याः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति मन्त्रिवराणां विचारान्। सरल सुरुचिकर सुरम्य संस्कृत संभाषण माध्यमेन निखिल विश्वे क्रांतिं जनाभिरुचिं च उत्पाद्यमानाः संस्कृत भारती इत्यस्य अखिल भारतीय संघटन मन्त्रिणः श्री दिनेश कामत वर्याः अद्य अस्माभिः सार्धं महत्वपूर्ण संवादाय समुपस्थिताः वर्तन्ते। आकाशवाण्याः संस्कृत साप्ताहिकी कार्यक्रमे अहं सुनील जोशी भवतां स्वागती कुर्वन् अत्यन्तं हर्षम् अनुभवामि। सुस्वागतं भवद्भ्यः संस्कृत सेवकेभ्यः। नमस्कारः। श्री कामत महोदयाः, सुललिता संस्कृत भाषा जनभाषा भवेत् इत्येव संस्कृत भारत्याः उद्देश्यम् अस्ति। संस्कृत सम्भाषणम् अतिरिच्य संस्कृते निहितं ज्ञान विज्ञानस्य संरक्षणे कीदृशाः प्रयासाः विधीयन्ते संस्कृत भारत्या? यस्यां कस्यां भाषायां वा भवतु, प्रप्रथम सोपानं तु सम्भाषणमेव। भाष्यते इति भाषा, एवं संस्कृते अन्यत् सर्वम् अस्ति, भाषणमेव नास्ति। इति कारणेन संस्कृतं मृतभाषा इति वदन्ति स्म। तदर्थं प्रथमसोपानरूपेण संस्कृतभारती प्राथमिकतां सम्भाषणाय एव दत्तवती। तदर्थं वयं घण्टाद्वयं ददातु, दशदिवसेषु भवान् संस्कृतेन सम्भाषणं कर्तुं शक्नोति इति सम्भाषणशिबिराणि एव वयं कुर्मः। एतादृशशिबिरेषु एतावत्पर्यन्तम् उपकोटिजनाः भागं गृहीतवन्तः। ततः अग्रे जनानां रुचिः भवति, इतोपि अधिकं पठनीयम्, इतोपि अधिकं ज्ञातव्यम् इति तेषामेव आग्रहः भवति। आग्रहं पूरयितुम् आपूर्ति कृते वयं विभिन्नयोजनाः स्वीकृतवन्तः। तत्र प्रतिसप्ताहे साप्ताहिकमेलनम्, तत्र सम्भाषणेन सह तेषाम् अपि कथाकथनं भवति। तत्र कथां ते शृण्वन्ति, तत्र सुभाषितस्य अभ्यासं कुर्वन्ति, संस्कृतगीतगायनं कुर्वन्ति। एतत् सर्वम् अपि पूरकरूपेण ते पठितुम् इच्छन्ति। तदर्थं वयं पत्राचारमाध्यमेन संस्कृतम् इति आरब्धवन्तः। इदानीम् एकादश भाषासु पत्राचारद्वारा संस्कृतं लक्षलक्षजनाः पठन्तः सन्ति। निश्चयेन महत्वपूर्णाः एते प्रकल्पाः समनुष्ठीयन्ते भवद्भिः जनजागृति सन्दर्भे संस्कृतक्षेत्रे। महाभागाः, बोधयन्तु कृपया अस्मान् यत् संस्कृतभाषायां निबद्धं ज्ञान विज्ञानं साम्प्रतिकं समाजं कथं प्रभवति उपकर्तुम्। ध्वनिशास्त्रं यद्दस्ति तत्तु सार्वकालिकं, यथा यस्यां कस्यामपि भाषायां भवतु उच्चारणं शुद्धं भवति चेत् तस्य विचारः स्फुटः भवति, सम्यक् जनाः अवगन्तुं शक्नुवन्ति। संस्कृतस्य उच्चारणम् अत्यन्तं शुद्धम् उच्चारणम्, केवलम् एकस्याः भाषायाः उच्चारणं नास्ति, पूर्ण उच्चारणशास्त्रमेव तत्र अस्ति। इति कारणेन केवलम् एकम् उदाहरणम् अहम् उक्तवान्। केवलं तावदेव न, इदानीं भगवद्गीता अस्ति, विश्वस्य अनेके विश्वविद्यालयेषु भगवद्गीता पाठ्यते। किमर्थं पाठ्यते? गीता तत्र डयटालजी अस्ति, सात्विक राजसिक तामसिक आहारस्य विवरणं दत्तवान् अस्ति, किं स्वीकरणेन भवतः स्वभावः कः भविष्यति। गीतां मेनेज्मेंट इन्स्टिट्यूट् मध्ये पाठयन्ति, तद् इदानीं मेनेज्मेंट कालेजेस् मध्ये पाठयन्तः सन्ति। अत्र भारते IIM अहमदाबाद, IIMB बेंगलुरु, इन्दोर् भगवद्गीता पाठ्यते। एवम् इदानीं गणितशास्त्रस्य ग्रन्थाः, यः फील्ड्स् मेडल् प्राप्तवान् मञ्जुलभार्गवः, सः वदति अहं यत्किमपि प्राप्तवान् अस्मि गणितशास्त्रे, नोबेल् पुरस्कार सदृश फील्ड्स् मेडल् अहं यत् प्राप्तवान् अस्मि, तस्य मुख्यम् एकं कारणम् अहं
संस्कृतं जानामि संस्कृते गणितशास्त्रग्रन्थाः खगोलशास्त्रग्रन्थाः सन्ति भवननिर्माणसम्बद्धं स्थापत्यवेदः अस्ति योगः आयुर्वेदः तु इदानीं विश्वे दिने दिने जनप्रिय विज्ञानरूपेण जनाः पठन्तः सन्ति एवं संस्कृते पञ्चचत्वारिंशत् लक्षपाण्डुलिपिग्रन्थाः सन्ति ज्ञानं विज्ञानसहितं प्राचीनविज्ञाने लोहशास्त्रे संस्कृतं कथमस्ति वैश्य अटोमिक् सैन्स् न्यूक्लियर् फिजिक्स् संस्कृते कथमस्ति केमिस्ट्री रसायनशास्त्रं फिजिक्स् एवं संस्कृते कृषिशास्त्रं संस्कृते कथमस्ति एवं संस्कृतं ज्ञानमयी भाषा अस्ति सत्यं सुस्पष्टं सुमधुरं ज्ञान विज्ञानयुतं च उक्तं भवद्भिः श्री कामतवर्याः भवन्तो मूलतः विज्ञान विषयस्य विशेष अध्येतारः ज्ञातारश्च इदानीं विश्वविद्यालयेषु विज्ञान विषयस्य छात्राणां कृते संस्कृत शिक्षणस्य नास्ति व्यवस्था वयं ज्ञातुम् इच्छामः यत् भारत सर्वकारीयायां नूतन शिक्षा नीतौ विज्ञानस्य छात्राणां कृते संस्कृत शिक्षण विषये का विद्यते व्यवस्था नूतन शिक्षा नीतौ तृतीय कक्षातः त्रिभाषा सूत्रम् इति उक्तमस्ति त्रिभाषा सूत्रे संस्कृत विषये जनानाम् आकर्षणमस्ति इति कारणेन अहं चिन्तयामि कोटि कोटि छात्राः संस्कृतं स्वीकरिष्यन्ति इति मम मतम् किमर्थम् इत्युक्ते संस्कृतं यथा गणितम् इव संस्कृतं संस्कृतं ज्ञानमयम् इति कारणेन इदानीं विज्ञानस्य छात्राः विभिन्न IITs मध्ये वयं पश्यन्तः स्मः छात्राः संस्कृतं पठितुम् इच्छन्ति अत्र IIT देहली मध्ये IIT गुवाहाटी IIT खड्गपुरम् IIT कानपुरम् IIT मुम्बई IIT रूड़की इदमिदानीं वयं IIT रूड़की मध्ये संस्कृतस्य मासत्रयस्य कक्षां वयं चालितवन्तः एवं विभिन्न IITs मध्ये संस्कृत विषयः आवश्यकः इति आग्रहः अस्ति IIT मुंबई मध्ये तु संस्कृत विषयं स्वीकृत्य PhDं कुर्वन्तः सन्ति छात्राः नूतन शिक्षा नीतौ अपि इदानीं यत्र कुत्रापि ते संस्कृतं स्वीकर्तुं शक्नुवन्ति मान्याः महोदयाः हितमितवचोभिः संवलितः सारगर्भितः संवादः भवद्भिः अयं संवादः श्रोतॄणां मन्ये मनांसि रञ्जयति समाजस्य कृते नैजः संस्कृतमयं जीवनं समर्प्यमानैः भवद्भिः आकाशवाण्याः संस्कृत साप्ताहिकी कार्यक्रमाय चापि नैजः संस्कृतमयः समयः कल्पितः एतदर्थं मुहुर्मुहुः धन्यवादाः नमो नमस्ते नमस्काराः चलो प्रगतिक शुरुआत करे चलो एक फैसला आज करे मास्क नहीं तो टोकेंगे कोरोना को रोकेंगे चलो इरादा करते हैं चलो कुछ वादा करते हैं मास्क नहीं तो टोकेंगे कोरोना को सुप्रथितानां संस्कृत प्रचार कार्य निरतानां दिनेश कामत वर्याणां प्रेरक वचांसि श्रुत्वा वयमाप्लाविताः जाताः अयि संस्कृत समाराधकाः आगच्छन्तु संस्कृत दिग्दर्शनी प्रभागे यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगिनी सुषमा कुमारी कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये सोमवासरे मंगलवासरे च द्विदिवसीय व्याकरण विभागीय अन्ताराष्ट्रिय आन्तर्जालिक संगोष्ठी समायोजिता उत्तर प्रदेशे स्वामी समर्पणानन्द वैदिक शोध संस्थान द्वारा द्विदिवसीय आन्तर्जालीय शोध संगोष्ठी गोपथ ब्राह्मणे विविध ज्ञान विज्ञानम् विषयम् आधृत्य आयोजिता ज्ञानपीठ पद्म विभूषणादि अलंकारैः समलंकृतः प्रोफेसर सत्यव्रत शास्त्री वर्यः स्वस्ति वाचनम् संस्थायाः दशाब्द पूर्त्यवसरे पत्रम् विलिख्य प्रोक्तवान् यत् भारतीय अनन्त ज्ञान परम्परायाः संस्कृत भाषायाश्च अन्ताराष्ट्रिय स्तरे सजवम् पुनः प्रतिष्ठापनार्थम् स्वस्ति वाचनम् संस्थायाः चिरस्मरणीयः आभ्यन्तर प्रयत्नः संस्कृतं विद्वत् समाजेन न कदापि विस्मारयितुं शक्ष्यते संस्कृत भारत्या सुभाषितं संस्कृतम् इति षण्मासावधिक साक्षात् प्रणाली संस्कृत पाठ्यक्रमस्य दीक्षान्त समारोहः आयोजितः कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये
ज्ञान योगी डॉक्टर श्रीकांत जी चकार ज्ञान स्रोत केन्द्रस्य लोकार्पण समारोह आयोजित। अयि रसिकाः श्रोतारः, अद्य बाल मनोवल्लरीति प्रभागे प्रस्तूयते वेदिका राइम्स सौजन्यात् प्राप्तं महाराष्ट्रस्य सांगलीस्थ विद्यालयस्य छात्रैः गीतं बालगीतमेकम्। मधुरं बालगीतं मान्यः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्य द्योतकं संस्कृत हिन्दी मैथिली भाषा संगमम्। प्रथमं वाक्यमस्ति, द्वादश जनवरी स्वामी विवेकानन्द वर्यस्य जन्मदिवसः भवति। पहला वाक्य है, 12 जनवरी स्वामी विवेकानन्द जी का जन्मदिवस होता है। मैथिली में 12 जनवरी के स्वामी विवेकानंद जी केर जयंती होइत अछि। द्वितीयं वाक्यमस्ति, एषः दिवसः युवा दिवस रूपेण परिपाल्यते। दूसरा वाक्य है, यह दिवस युवा दिवस के रूप में मनाया जाता है। मैथिली में ई दिन युवा दिवस के रूप में मनाओल जाइत अछि। तृतीयं वाक्यमस्ति, सः अखिल विश्वे वेदांतस्य प्रचारम अकरोत्। तीसरा वाक्य है, उन्होंने सारे विश्व में वेदांत का प्रचार किया। मैथिली में ओ भरी दुनिया में वेदांत का प्रचार कैलहि। चतुर्थम वाक्यमस्ति, तस्य पितुः नाम विश्वनाथ दत्तः आसी। चौथा वाक्य है, उनके पिता का नाम विश्वनाथ दत्त था। मैथिली में हुनक पिता का नाम विश्वनाथ दत्त छलनी। पंचमं वाक्यमस्ति, स्वामी रामकृष्ण परमहंसः तस्य गुरु आसी। पांचवा वाक्य है, स्वामी रामकृष्ण परमहंस उनके गुरु थे। मैथिली में स्वामी रामकृष्ण परमहंस हुनक गुरु छलाह। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे जनवरी मासस्य द्वितीये सप्ताहे घटितानाम् इतिहासगतानाम् घटनानाम् उल्लेखो विधीयते। जनवरी मासस्य एकादशे दिनांके आमानिता जय जवान जय किसान इत्युद्घोष जनकस्य भारतस्य पूर्व प्रधानमन्त्रिणः लालबहादुर शास्त्रिणः पुण्यतिथिः। जनवरी मासस्य एकादशे एव दिनांके स्वामिनः विवेकानन्दस्य भारतीय परम्परा विज्ञानयोः उन्नायकस्य महर्षेः महेश योगिनः छत्रपति शिववीरस्य मातुः जीजाबाय्याश्च जन्मदिवसः। अस्यैव मासस्य चतुर्दशे दिनांके आसीत् सुप्रसिद्ध संस्कृत विदुषः साहित्यकारस्य च विद्यानिवास मिश्र वर्यस्य जन्मदिवसः। अयि प्रियाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तन वेला सम्प्रति समापन्नास्ति। कार्यक्रममिमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वीयोद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल संकेतोऽस्ति संस्कृत साप्ताहिकी sanskritsaapthaikee@gmail.com इति। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अंकम् आदाय पुनः उपस्थास्यामहे।
भवेत् तावत् मंगलम्।